ॐ शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणारातहव्याशमिन्द्रा सोमा सुविताय संयोः शन्न इन्द्रा पूषणा वाजसातौ स्वाहा ॐ शन्नो भग शमुना शंसोऽस्तु शन्न पुरन्धि शमसन्तुरायः शन्न सत्यस्य सुवमस्य शंसः शन्नार्यमा पुरुजातोऽस्तु स्वाहा ॐ शन्नो धाता शमुधत्ता नो अस्तु शन्न भुरोचि भवतु सधाभिः शं रोदसे बृहते शन्नाद्रि शन्नो देवानां सुभवानि सन्तु स्वाहा ॐ शन्नो अग्निज्योतिरनीकोऽस्तु शन्नो मित्रावरुणावश्विनाशम् शन्न सुकृतां सुकृतानि सन्तु शन्न शिरो अभिवातु वातः स्वाहा ॐ शन्नो द्यावा पृथिवी पूर्वहूतौ शमन्तरिक्षम् दृशेनो अस्तु शन्नवोषधीर्वनिनो भवन्तु शन्नो रजसस्वतिरस्तु जिष्णुः स्वाहा ॐ शन्न इन्द्रावसुभिर्देवोऽस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वष्टाग्नाभिरिह शृणोतु स्वाहा ॐ शन्न सोमो भवतु ब्रह्म शन्नः शन्नो ब्राह्मणा शनु सन्तु यज्ञाः शन्न सरूणामितयो भवन्तु शन्न प्रस्य शम्भस्तु वेदिः स्वाहा ॐ शन्न सूर्यगुरु चक्षावुदेतु शन्न शतस्रा प्रदिशो भवन्तु शन्न पर्वता भुवयो भवन्तु शन्न सिन्धवा शनु सन्त्वापः ॐ शन्नो दितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुत सर्गाः शन्नो विष्णो शमभूषानो अस्तु शन्नो भवित्रम् शम्भस्तु वायुः स्वाहा ॐ शन्नो देवा सविता त्रायमाणः शन्नो भवन्तु शशो विभातिः शन्न वर्जन्यो भवतु प्रजाभ्यः शन्न क्षेत्रस्य पतिरस्तु शम्भुः स्वाहा ॐ शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती साधिभिरस्तु शमभिशाच शमुराभिशाचः शन्नो दिव्याः वाभिवाः शन्नो अप्याः स्वाहा ॐ शन्न सत्यस्य रतयो भवन्तु शन्नो अर्वन्ता शमु सन्तु गावः शन्नर्भवा सुकृता सुहस्ताः शन्नो भवन्तु पितरो हवेषु स्वाहा ॐ शन्नो अजये कपा देवोऽस्तु शन्नो हिर्वुद्भ्यः शं समुद्रः शन्नो अपानपातेरुदस्तु शन्न वृष्णिर्भवतु देवगोपा स्वाहा ॐ इन्द्रो विश्वस्य राजधीशन्नो अस्त्वद्युपदेशं चतुष्पदे स्वाहा ॐ शन्नो वातापवतां शन्नस्तपतु सूर्यः शन्न कनिक्रदद्देवः पच्चन्योऽभिवर्षतु स्वाहा ॐ महानिशम्भवन्तु नः शं रात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुण शन्न इन्द्राभूषणा वाजसादौ शमिन्द्रा सोमा सुविताय संयोः स्वाहा ॐ शन्नो देवीरभीष्टया आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः स्वाहा ॐ द्यौः शान्तिरन्तरिक्षम् शान्ति पृथिवी शान्तिराप शान्तिरोषधया शान्तिः वनस्पधया शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वम् शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि स्वाहा ॐ तत्सत् शुरुदेव इदम् पुरस्ताच्छुक्रमुच्चरत्
పశ్చిమ శరదశతం జీవేమ శరదశతం శృణుయామ శరదశతం ప్రభ్రవామ శరదశతమదీనా శ్యామ శరదశతం భూయశ్చ శరదశత స్వాహా. ఓం యజ్జాగ్రతో దూరముదైతి దైవం తదు సుప్తస్య దథైవైతి దూరంగమం జ్యోతిషాం జ్యోతిరేకం